एष रेडियो नेपालः सम्प्रति समाचारः श्रूयन्ताम् प्रवाचकः उपेन्द्र दाहालः। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः भाषते बहुसंस्कृतियुक्तस्य लोकतान्त्रिक समाजस्य निर्माणादेव राष्ट्रियैकता सबलायते। ललितपुरस्य थेचोस्थाने ह्यः आयोजिते नवदुर्गा भवानी देव्याः 12 वर्षीय यात्रायाः समापन समारोहे प्रधानमन्त्री प्रचण्डः अवदत् स्वस्य संस्कृतेः संरक्षणं संवर्धनं च सर्वेषां दायित्वं वर्तते। प्रधानमन्त्री प्रचण्डः नेपालस्य संविधानेनैव धार्मिक स्वतन्त्रतां संस्थाप्य प्रत्येकं नेपालिनः कृते स्वस्य भाषा लिपि सांस्कृतिक सभ्यता सम्पदां संरक्षणाधिकारस्य व्यवस्थाभितास्ति इति प्रत्यपादयत्। प्रधानमन्त्री प्रचण्डः अवदत् वर्तमान व्यवस्थायाः समापनापेक्षिणः तत्त्वस्य विरुद्धे संघर्षः जनस्तरादेव प्रतिरोधश्च आवश्यकौ स्तः। पूर्वेद्युः एव हेटौडोपमहानगरपालिकायाः नवमवडा क्षेत्रवर्तिनी लामसुधे धापस्थाने निर्मितं मानव सेवाश्रमस्य भवनम् उद्घाटयन् प्रधानमन्त्री प्रचण्डः भाषत आश्रमेण विधीयमानैः कार्यैः सर्वकारः जागरितो वर्तते। प्रधानमन्त्री प्रचण्डः 7 प्रदेशेषु मानव सेवाश्रमस्य भवनानि निर्मातुम् मार्ग मानवानाम् उद्धाराय यातायात साधनानि व्यवस्थातुम् 10,000 असहायेभ्यः आर्थिक सहयोगं विधातुम् च सर्वकारः तत्परोऽस्तीति असूचयत्। नेकपा एकीकृत समाजवादी दलस्य अध्यक्षः माधव कुमार नेपालः भाषते गणतन्त्रस्य विकल्पो राजतन्त्रं भवितुं न शक्नोति। नेकपा एकीकृत समाजवादी दलस्य दोलखा जनपद समितेः 10मं अधिवेशनं ह्यः उद्घाटयन् अध्यक्षो नेपालः गणतन्त्रे न्यूनता दुर्बलतासु सतिष्वपि तद्विमृश्य सुधारः कर्तुं शक्यते इति चर्चयन् परं गणतन्त्रस्य विकल्पो राजतन्त्रं भवितुं न शक्नोतीति अतर्कयत्। नेकपा एमाले दलस्य अध्यक्ष केपी शर्मा ओली भाषते देशस्य विकासाय एमाले दलस्य विकल्पो नास्ति। वैतडी जनपदस्य झुलाघाट स्थानात् 5 थर जनपदस्य चिवा भन्जाङ स्थान पर्यन्तं सञ्चाल्यमानस्य समृद्धेः संकल्पाभियानस्य क्रमे ह्यः 5 थर जनपदस्य फिदिम स्थाने आयोजिते कार्यक्रमे अध्यक्ष ओली झुलाघाट स्थानात् चिवा भन्जाङ पार्यन्तिकी यात्रा विकास निर्माणेन सहैव जनविश्वासं वर्धयितुं सञ्चालितेति अवोचत्। अद्य चिवा भन्जाङ स्थाने कार्यक्रमं विधाय एमाले दलस्य समृद्ध्यर्थं संकल्पाभियानं समाप्तिम् एति। नेपाली कांग्रेस दलस्य महामन्त्री विश्वप्रकाश शर्मा कथयति कांग्रेस दलाय नूतन समाह्वयान् प्रतिकर्तुं समर्थं नेतृत्वम् आवश्यकं वर्तते। कांग्रेस दलस्य गलकोट नगर समित्या ह्यः बागलुङ जनपदस्य गलकोट स्थाने आयोजिते स्वागत कार्यक्रमे महामन्त्री शर्मा अवोचत् वर्षद्वयस्य पश्चात् सम्पत्स्यमानेन महाधिवेशनेन नूतनं नेतृत्वं चेष्यते। महामन्त्री शर्मा आगामिनी फाल्गुन मासे सम्पत्स्यमानेन महाधिवेशनोपवेशेन दलाय दिग्दर्शनं विधास्यते। महामन्त्री शर्मा अभाषत देशाय अतः परं न केवलं विकासः अपितु गुणस्तरीय विकासः आवश्यको वर्तते। नेपाली कांग्रेस दलस्य महामन्त्री गगन कुमार थापा भाषते दलस्य विधानं व्यवस्थां च परिमार्ज्य महाधिवेशनं विधातव्यम्। नेपाली कांग्रेस दलस्य ह्यः पाल्पा जनपदीय प्रथम सम्मेलने महामन्त्री थापा दलस्य अभ्यन्तरे समूहोपसमूहानां निर्माणस्य प्रवृत्तेः वर्धनाद् दलं सम्यक् अग्रे वर्धयितुम् आगामिनी महाधिवेशने विधानं परिमार्ज्य एव निर्वाचनं विधातव्यमिति विचारं व्यक्तवान्। महामन्त्री थापा महाधिवेशने न केवलं प्रतिनिधिभ्यः अपितु अतः परं विधानं परिमार्ज्य सर्वेभ्यः क्रियाशील सदस्येभ्यः मतदानस्य व्यवस्थां विधाय एव दलाभ्यन्तरस्य समूहोपसमूहानां निर्माणस्य प्रवृत्तेः अन्तो भवतीति अतर्कयत्। अद्य विवाह पञ्चमी पर्व नेपाले सभक्ति भगवतः श्रीरामचन्द्रस्य मातुः जानक्याश्च पूजाराधने विधाय समाद्रियते। अवसरेऽस्मिन् जनकपुरे महत धार्मिक मेलापकम् आयोजितमस्ति।
यत्र देशस्य सुदूर भूभागेभ्यः भारतदेशाच्च श्रद्धालवो भक्तजनाः उपतिष्ठन्ते। अद्य प्रत्युषादेव धनुषसागर गंगासागरयोः स्नानं विदाय भगवतः श्रीरामचन्द्रस्य जगज्जनन्याश्च दर्शनपूजनार्थं श्रीरामजानक्योः मन्दिरयोः दर्शनार्थिनां विपुल सम्मर्दो दृश्यते। पुरा त्रेतायुगे मर्यादा पुरुषोत्तमेन श्रीरामेण राजर्षेर्जनकस्य प्रतिज्ञां प्रपूर्य तदीय सुपुत्र्या सीतया सह अस्यामेव तिथौ विवाहो विहित इत्यालक्ष्य भक्त सज्जन महाजन पूजक कीर्तकानां भव्या वरयात्रा राममन्दिरात् जानकी मन्दिरम् एत्य उभयोः आदर्शपात्रयोर्विवाहं सम्पादयति। इयं शोभायात्रा सवाद्यवादनं जनकपुरनगरं च परिक्रामति। नेपाल भारतयोर्मध्ये बहुभ्यः दशकेभ्यः स्थापितान् धार्मिक सांस्कृतिक सामाजिक राजनीतिक सम्बन्धान् इतोपि दृढयितुम् अनेन पर्वणा सातिशयं महत्वपूर्णा भूमिका निर्व्यूढा वर्तते। सप्ताहव्यापिनः श्री सीताराम विवाह पञ्चमी महोत्सवस्य अन्तर्गतम् अद्य दिवा स्वयंवरस्य सायं शुभविवाहस्य च कार्यक्रमो वर्तते। गत मार्गशीर्ष मासस्य षड्विंशे दिवसे नगर दर्शनोपक्रमेण श्री सीताराम विवाह पञ्चमी महोत्सवः प्रारब्धः आसीत्। चिकित्सा विज्ञान राष्ट्रिय प्रतिष्ठानेन वीर चिकित्सालय मस्तिष्कस्य उपचारेण सह अध्ययनाय अनुसन्धानाय च राष्ट्रिय मस्तिष्कोपचार केन्द्रस्य स्थापना विहिता अस्ति। प्रतिष्ठानस्य उपकुलपतिः डाक्टर भूपेन्द्र कुमार खड्का नेपाले प्रथमवारं मस्तिष्क सम्बद्ध रोगस्य उपचाराय अध्ययनाय अनुसन्धानाय च केन्द्रस्य स्थापना विहिता अस्ति इति समस्पष्टयत्। इतः पूर्वं नेपाले मस्तिष्कस्य उपचारस्य व्यवस्था नासीत्, परन्तु अध्ययनाय अनुसन्धानाय च कोऽपि निकायो न वर्तत। अस्मादेव केन्द्रात् गत मार्गशीर्ष मासस्य 24 दिवसात् मस्तिष्कस्य उपचाराय विशेष स्वास्थ्योपचार सेवा प्रारब्धास्तीति चिकित्सालयस्य निमित्त निर्देशकः डाक्टर श्रवण कुमार थापा अज्ञापयत्। संचार सूचना प्रविधि मन्त्री रेखा शर्मा निगदति नेपालस्य संस्कार संस्कृति परम्पराणां संरक्षणाय नवीन सन्तत्या सक्रियया भाव्यम्। ह्यः काष्ठमण्डपे आयोजितायां मध्यपश्चिमाञ्चल साहित्य परिषदः सप्तम्यां साधारण सभायां मन्त्री शर्मा यूनां सक्रियतया एव देशे राजनीतिक परिवर्तनं सम्भूतमिति भासमाना समाजस्य विकृति विसंगतीनाम् अन्ताय संस्कृतेः संरक्षणाय च नवीन सन्ततेः सक्रियता बलं प्रादात्। मन्त्री शर्मा अकथयत् अग्रज व्यक्तिभिः विगत समये निरूढायाः भूमिकायाः संस्कारस्य च नवीन सन्तत्यै हस्तान्तरणम् आवश्यकं वर्तते। भौतिक पूर्वाधार यातायात मन्त्री प्रकाश ज्वाला गदति निर्धारित समय एव निर्माण कार्याणां पूर्ण समर्थाः व्यवसायिनः पुरस्क्रियन्ते। कपिलवस्तु जनपदस्य सुरही खोलिकायां निर्मितं सेतुं ह्यः उद्घाटयन् मन्त्री ज्वाला निर्माण कार्याणां सम्पादनाभावेन कतिपय निर्माण संस्थाः कलंकिताः जायमानाः सन्ति इति सन्दर्भे यथासमयं कार्यसम्पादिकाः संस्थाः सर्वकारेण प्रतिवर्षं सम्मान्यन्ते इति प्रावोचत्। अवसरे मन्त्री ज्वाला लुम्बिनी प्रदेशस्य भालुवाङ स्थानात् चन्द्रौटा स्थान पार्यन्तिकस्य मार्गस्य सम्भाराय पुनः निर्माणाय च प्रयत्यते इति समाश्वासयत्। एकविंशे दोहा सम्मेलने भागं गृहीत्वा परराष्ट्रमन्त्री एनपी साउद ह्यः स्वदेशं प्रत्यावृतो वर्तते। गत रविवासरे कतार देशे प्रारब्धे एकविंशे दोहा मञ्चोपवेशे सहभागी भूत्वा स्वदेश प्रत्यावर्तनस्य क्रमे त्रिभुवनान्तरराष्ट्रिय विमानस्थले ह्यः आयोजिते पत्रकार सम्मेलने मन्त्री साउद आत्मनः कतार देशे विद्यमान समये इजरायल देशे विलोपितस्य नेपाली विद्यार्थिनः विपिन जोशिनः उन्मोचनस्य विषय गभीरेण उत्थापितः इति अज्ञापयत्। इति समाचाराः।